अथैकोनविंशोऽध्यायः। सूत उवाच महीपतिस्त्वत तत्कर्म गर्ह्यम् विचिन्तयन् आत्मकृतं सुधुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि ध्रुवं ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामं त्वघनिष्कृताय मे यथा न कुर्यां पुनरेव मद्धाम् अद्यैव राज्यं बलमृद्धकोशं प्रकोपित ब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत् पापीयसीधीः द्विजदेवगोभ्यः स चिन्तयन्नित्तम् अथाशृणोद्यथा मुनेः सुतोक्तो निर्वृतिस्तक्षकाख्यः स साधुमेनेन चिरेण तक्षकानलम् प्रसक्तस्य विरक्तिकारणम् अतो विहायेममुं च लोकम् विमर्शितो हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवाम् अधिमन्यमान उपाविशत्प्रायममर्त्यनद्याम् या वैलसत् श्रीतुलसी विमिश्र कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री पुनातिलोकान् उभयत्र शेषान् कस्ताम् न सेवेतमरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशम् प्रति विष्णुपद्याम् दध्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनम् पुनानाम् महानुभावा मुनयः स शिष्याः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिर्वसिष्ठश्च वनः शरद्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च पराशरो गाधिसुतोऽथ राम उथत्य इन्द्रप्रमदेद्मवाहौ मेधातिथिर्देवल आर्ष्टिशेणो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिः द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतान् अभ्यर्च राजा शिरसा ववन्दे सुकोपविष्टेष्वततेषु भूयः कृतप्रणामः स्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता उपस्थितोऽग्रे अभिगृहीतपाणिः राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचात् दूराद्विसृष्टं बदगर्ह्यकर्म तस्यैव मेघस्य परावरेशो व्यासक्तचित्तस्य गृहेष्वभीक्ष्णम् निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमाशु दत्ते तम्मोपयातं प्रतियन्तु विप्र गङ्गा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वा दशत्वलं गायत विष्णुगाताः पुनश्च भूयाद्भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु याम् उपयामि सृष्टिम् मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राजाध्यवसाययुक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्याः स्वसुतन्यस्तभारः एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैः मुदा मुहुः दुन्दुभयश्च नेदुः महर्षयो वै समुपागताये प्रशस्य साद्वित्यनुमोदमानाः ऊचुः प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपम् न वा इदं राजर्षिवर्यचित्रम् भवत्सु कृष्णम् समनुव्रतेषु ये ध्यासनम् राजकिरीटजुष्टम्
सद्यो जहुः भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महेद्य कलेवरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं यास्यत्ययं भागवतप्रधानः आश्रुत्य तदृषिगणवचः परीक्षित् समं मधुच्युत् गुरुचाव्यलीकम् आभाषतैनान् अभिनन्द्य युक्तान् शुश्रूषमाणः चरितानि विष्णोः समागता सर्वत एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहाथवामुत्र च कश्चनार्थ ऋते परानुग्रहम् आत्मशीलम् ततश्च वः पृच्छ्यमिमं विपृच्छे विश्रभ्य विप्रा इति कृत्यतायाम् सर्वात्मना म्रियमाणैश्च कृत्यम् शुद्धं च तत्रामृषताभियुक्ताः तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामटमानोऽनपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेषः तं द्व्यष्टवर्षं सुकुमारपाद करोरुबाह्वं सकपोलगात्रम् चार्वायताक्षोन्नसतुल्यकर्ण सुब्रवाननं कम्बुसुजातकण्ठम् निगूढजत्रुं पृथुतुङ्गवक्षसम् आवर्तनाभिं वलिवल्गूदरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभं श्यामं सदा पीच्य वयोङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयः स्वासनेभ्यः तल्लक्षणज्ञापि गूढवर्चसं स विष्णुरातो अधितया आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्यबुधा स्त्रियोर्भका महासने सोपविवेश पूजितः स संवृतस्तत्र महान् महीयसां ब्रह्मर्षि देवर्षि संघैः व्यरोचतालं भगवान् यथेन्दुः ग्रहर्क्षतारानिकरैः परीतः प्रशान्तमासीनमकुण्ठमेधसं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्नावहितः कृताञ्जलिः नत्वा गिरा सूनृदयान्वपृच्छत् परीक्षिदुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याः क्षत्रबन्धवः कृपयातिथिरूपेण भवद्विस्तीर्तकाः कृताः येषां संस्मरणात् पुंसां सद्यः शुध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्श पादशौचासनादिभिः येषां संस्मरणात् पुंसां सद्यः शुध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्श पादशौचासनादिभिः सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेय प्रीत्यर्थं तद्गोत्रस्यात्तबान्धवः अन्यथा ते व्यक्तगतेः दर्शनं नः कथं नृणां नितरां म्रियमाणानां संसिद्धस्य वनीयसः अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यम् अथो जप्यं यत्कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययम् नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते ह्यवस्थानम् अपि गोदोहनं क्वचित् सूत उवाच एवमाभाषितः पृष्टः स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां प्रथमस्कन्धे 19. श्रीहरये नमः श्रीहरये नमः
श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।